द्वितीयस्कन्धः अथ अष्टाविंशोऽध्यायः 28 chapters from श्लोका 34। एवं हरो भगवति प्रतिलब्धभावः भक्त्या द्रवहृदय उत्पुलकः प्रमोदात् औत्कण्ठ्य बाष्पकलया मुहुरर्ध्यमानः तच्चापि चित्तबडिशं शनकैर्वियुङ्क्ते मुक्ताश्रयं यर्हि निर्विषयं विरक्तम् निर्वाणमृच्छति मनः सहसा यथार्चिः आत्मानमत्र पुरुषः अव्यवधानमेकम् अन्वीक्षते प्रतिनिवृत्तगुणप्रवाहः सोऽप्येतया चरमया मनसो निवृत्त्या तस्मिन् महिम्न्यवसत् वसितः सुखदुःखबाह्ये हेतुत्वमप्यसति कर्तरि दुःखयोर्यत् स्वात्मन् विधत्त उपलब्ध परात्मकाष्ठः देहं च तं न चरमस्थितमुत्थितं वा सिद्धो विपश्यति यतोऽद्यगमत्स्वरूपम् दैवादुपेतमत दैववशादपेतम्
परिकृतं मदिरामगन्धः देहोऽपि दैववशगः खलु कर्म यावत् स्वारम्भकं प्रति समीक्षत एव सासुः तं सत्प्रपञ्चमतिरूढसमाधियोगः स्वाप्नं पुनर्न भजते प्रतिबुद्धवस्तुः यथा पुत्रा च वित्ता च पृथन्मर्त्यः प्रतीयते अप्यात्मत्वेनाभिमतात् देहादे पुरुषस्तथा यथोन्मुखाद् विस्फुलिङ्गात् भूमाद्वापि स्वसम्भवात् अप्यात्मत्वेनाभिमतात् यथा गृहे पृथगुल्मुखात् भूतेन्द्रियान्तःकरणात् प्रधानाजीवसंहितात् आत्मा तथा पृथक् दृष्टा भगवान् ब्रह्म संहितः सर्वभूतेषु च आत्मानं सर्वभूतानि च आत्मनि
ईक्षेतानन्यभावेन भूतेष्विव तदात्मताम् त्रयोनिषु यथा ज्योतिः एकं नाना प्रतीयते योनीनां गुणवैषम्यात् तथात्मा प्रकृतौ स्थितः तस्मादिमां स्वां प्रकृतिम् दैवीं तदतदात्मिकाम् दुर्विभाव्यां पराभाव्य स्वरूपेणावतिष्ठते